वामाङ्कारूढ सीतामुखकमलविल्लोचनं हीनदावं नानालङ्कारदीप्तं दन्ततमरुजटामण्डलं स्तोत्रं चरितं रघुनाथस्य शतकोटिपुरस्सरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतां जटामुकुटमण्डितं सा सेतूनुतनद्भानपानं रक्तं चरान्तकं स्वलीलया जगत्पातो मविद्भूतवजं विभं रामरक्षापटे प्राज्ञः पापत्य सर्वकामधां सुनो मे राघवः पादो भानं दशरथात्मजः कौसल्ययोधो पादो विश्वामित्रः प्रियः सुतिः ग्रहणं पादो मुखस्तुतामुखं सौमित्रवत्सलः जिह्वं विद्यार्जित् पादो खण्डं वर्धपञ्चतः स्कन्दो जिव्याजो पादो विजोभग्नेशकारमुखः स्कन्दो दिव्याजो वा पादो विजोभग्नेशकारमुखः करौ सीतापतिः पादो हृदयं जपदाग्निचित् मध्यं पादो कण्ठं श्रीराविं जाम्बवदाश्रयः सुग्रीवेशकटिः पादो शत्रुणे नमस्प्रभुः ऊरुरघोत्तमः पादो रक्षप्रणनाशकरोत् धौर्णे सेतुकृतः पादो जङ्गेः दशमुखान्तकः पादो विवेशनश्रीधरः पादो रामोऽखिलवपुः एतां रामबलोपेतां रक्षाय सुकृते पठेत् सजीरायी सुखी पुत्रे विजयी विनयी भवेत् पातालभूतलव्योमाचरणाचिद्विचारिणः न द्रष्टुमभिषक्तास्ते रक्षितं रामनामाभिः रामेतरावचेत रामचन्द्रेतवास्मलान् नरो न लभ्यते पापे भुक्तभुक्तिं च विन्दते जगज्जत्रैकमन्त्रेण राम नाम रक्षितं यः कण्ठे ददायेत् तस्याकरस्था सर्वसिद्धयः वज्रभञ्जरनामेतं यो रामकवच स्मरेत् अव्याहताज्ञा सर्वत्र लभते जीवङ्गणम् अधिष्ठावान् यदा स्वप्ने रामरक्षामिमां हराः तथा लिखितावान् प्रातः प्रबुद्धो बृतकौतकः आरामः कल्पवृक्षाणामिमातरामः सकलामताम् अभिरामस्त्रीलोकानां रामः श्रीमान् धनप्रभुः करुणरूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षसेना कृष्णाजिनाम्भरो फलामलासनो दान्तो तपसो ब्रह्मचारिणो पुत्रो दशरथस्यातो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठः सर्वधनस्मतां रक्षक्रुनहङ्कारो तायेतानो रघोत्तमो आत्ता सत्यातुरसा विश्वसाय निसङ्गसङ्गिनो रक्षणाय मम रामलक्ष्मणाय वक्रपदे सदैव गच्छतान् तन्नद्धः कवची कट्ठी च बाणसारो युवा गच्छान्मनोरदान्नस्ति रामः पार्श्वलक्ष्मणः रामो दासरथः शूरो रक्षणानुसारो बलिः पाकूचः पूर्णः कौसल्ययो रघोत्तमः वेदान्तवेद्यो ईश्वरानुपुरुषोत्तमः जानकीवल्लभश्रीमान् प्रमेय पराक्रमः इत्येतानि नित्यं मत्मक्तसिद्धान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्तोऽर्थं धयः अश्वमेधादिकं पुण्यं सम्प्राप्तोऽर्थं रामं दूर्वादनस्यां पत्रार्थं वेदवासं त्वमन्त्रिणादते संसारिणो नराः रामं लक्ष्मणपूर्वाचनं रघुवरं सीतापतिस्वतान् नमामि श्रीरामचन्द्रशरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालु नान्यं जानेनैव जानेन जाने दक्षिणे रक्षणायस्य वामे जनकात्मजः ऊर्ध्वे मार्तेरस्य तं वन्दे रघुनन्दनम् ఆంజనేయ స్వామికి రామరక్షా స్తోత్రంతో పూజ జరుగుతుందండి. రాజీవనేత్రం రఘువంశనాథం కారుణ్యరూపం కరుణాకరంతం శ్రీరామచంద్రం శరణం ప్రపద్యే మనోజవం మారుతుల్యవేగం జితేంద్రియం ఉత్తమతాం వరిష్టం మాతాత్మజం బాణవియోధముక్తిం శ్రీరామదూతం శరణం ప్రపద్యే పూజం తం రామ రామేతి ముదం మధురాక్షరం ఆలోక్య శాఖా వందే వాల్మీకిగోకులం आपदामपहत्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं पूजो रमाम्यहं मज्जनं भौरीजानामज्जनं सुखसम्पदां तद्धनं यमदूतानां रामं रामेहं गज्जनं रामो रामनिष्ठाद्येते रामं रामेहं भजे रामेणामेहं निर्हता निशाचरचन्द्रो रामाय तस्मै नमः रामन्नास्ति पराय